ॐ सूर्याय नमः चक्षुषोपनिषत् ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्राह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ नमः अस्याः विद्यायाः अहिर्बुद्या ऋषिः गायत्री चन्दः सूर्यो देवता चक्षुरोगनिवृत्तये जपे विनियोगः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्दो तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुष्प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः करुणाकरायामृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः केचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमया तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ तेजस्तिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः नम अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो नस्यां तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुष्प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमया तमसो मा ज्योतिर्गमया मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो न तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुष्प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमो करुणाकरायामृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो नस्यां तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः नमो अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमया तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो नस्यां तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो न तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुष्प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः करुणाकराय अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो नस्यां तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः करुणाकराय अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमया तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो नस्यां तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुष्प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमो अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमया तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ तेजस्तिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो न तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः नम अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्धो न तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुष्प्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः करुणाकराय अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् सुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः ॐ चक्षुश्चक्षुश्चक्षुस्तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथाहम् अन्थो नस्यां तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुप्रतिरोधकदुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः करुणाकराय अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्याया क्षितेजसे नमः केचराय नमः महते नमः रजसे नमः तमसे नमः असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमया उष्णो भगवान् शुचिरूपः हंसो भगवान् सुचिरप्रतिरूपः य इमां चक्षुष्मतीं विद्यां ब्राह्मणो नित्यमधीते न तस्य अक्षिरोगो भवति न तस्य कुले अन्धो भवति अष्टौ ब्राह्मणान् ग्राहयित्वा विद्यासिद्धिर्भवति विश्वरूपं गृणीणं जातवेदसं हिरण्मयं पुरुषं ज्योतिरूपं तपं तं सहस्ररश्मिः सतदा वर्तमानः पुरः प्रजानामुदयत्येष सूर्यः ॐ नमो भगवते आदित्याय अक्षितेजसे अहो वाहिनी वाहिनी स्वाहा ॐ नमो भगवते आदित्याया सूर्यायाहो वाहिन्यो हो वाहिनी स्वाहा ॐ शां ति शां ति शान्तिः इति कृष्णयजुर्वेदमूलचाक्षुषोपनिषत्